एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम् मौञ्जे कृष्णाजिनतरं नाहेज्ञो भवीदिनं बालेन्द्रविरदन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् चित्ररत्न विचित्रांगं चित्रमाला विभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकम् मूषिकोत्तमहारोग्य देवासुर महार्हवेयोत्पुदामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नर गन्धर्व सिद्ध विज्ञाधरैः सदा स्तूयमानं महात्मानं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्ध्यप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं यः पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। ॐ गं गणपतये नमः।